तत्र मम प्रदत्तः विषयः अपवर्गविषये अपवर्गसूत्रं निरूप्यते। प्रमेयनिरूपणावसरे दुःखसूत्रोत्तरम् इदानीं तदत्यन्तविमोको अपवर्गः इति तत्र सूत्रम् अभिहितं। तदत्यन्तविमोको अपवर्गः इत्यत्र तत्शब्देन विमोकः इत्यस्ति। तदत्यन्त विमोक्षोपवर्गः विमोक्षोपवर्गः। अन्यत्रापि सूत्रे अत्यन्त विप्रमोक्षः वा कोऽपि शब्दः वर्तते। चिन्ता नास्ति, महान् दोषः नास्ति, दोषः कोऽपि नास्ति, पुस्तके तथैव स्यात् न चिन्ता तत्र विचारः। एवं तदत्यन्तविमोक्षो अपवर्गः इति अभिहितं। तत्शब्देन कस्य ग्रहणम् इत्युक्तौ बाधनालक्षणो दुःखम् इति तत्र लक्षणं दुःखम् इति पूर्वं तत्र उक्तं। तत्शब्देन दुःखस्यैव तत्र ग्रहणं भवति। तादृशदुःखस्य दुःखेन विमोक्षः अपवर्गः इति यथाश्रुतः अर्थः भवति। तत्र भाष्यकारेण तेन दुःखेन जन्मना विमोक्षः इति तत्र व्याख्यानं कृतं। जन्मना इति कुतः उक्तम् इति वार्तिककारेण तत्र तस्य विवरणं क्रियते। केवलदुःखस्य विमोक्षः एव अपवर्गः इति न, किन्तु दुःखसाधनीभूतानां सर्वेषां शरीर इन्द्रियादीनामपि तत्र विमोक्षः अपेक्षते। तस्यैव च अत्र अपवर्गरूपता इष्टा इति कृत्वा दुःखपदस्य मुख्यगौणसाधारणं भवति इति तादृशदुःखेन विमोक्षः एव अपवर्गः इति निरूपितम्। एवञ्च स्वमतरीत्या तावत् तादृश एकविंशतिदुःखध्वंसः इति यदुच्यते स एव इदानीं मोक्षः इति उपपाद्य इतः परं इत्यनेन सूत्रे दुःखजन्म इति जन्मपदग्रहणं कृतं। तस्य ग्रहणं स्यात् शरीरादीनां सर्वे एकविंशतिदुःखानां न दुःखस्य जन्म न दुःख तथा च तत्कारणीभूतानाम् इति विवक्षया कारणम् इति दुःखकारणम् इति शरीरेन्द्रियादिकं दुःखकारणम् इति रीत्या अतः जन्मपदग्रहणेन वार्तिककारणेन तथैव व्याख्यातं। जन्मना इति ग्रहणादेव शरीरादीनां तत्र ग्रहणं भवति इति। तत्र तेन दुःखेन अत्यन्तं विमुक्तः अपवृक्तः भवति। मया एवं गृहीतमस्ति, जन्मना इति अस्ति किल, तत्र प्रेत्यभावः इति अस्ति। मृत्वा पुनर्जन्म, प्रेत्यभावः मृत्वा पुनर्जन्म। तत्र तत् शरीरमेव विवक्षितं। शरीर अनुषक्ताः एव एते सर्वे वर्तन्ते। एते सर्वेपि दुःखशब्दिताः शरीर अनुषक्ताः भवन्ति। तथैव भाष्यमस्ति, प्रेत्यभाव इत्यत्र भाष्यं तथा दृष्टमस्ति। अतः जन्मशब्देन शरीरं विवक्षितं, शरीर अनुषक्ताः सर्वेपि एकविंशति इति परिगणनं यदा क्रियते तदानीम् एकविंशतिपदार्थेषु अनुगतं दुःखत्वजातिमति तत्कारणेषु सर्वत्र अनुगतं किञ्चित् पारिभाषिकं दुःखत्वं परिकल्प्य खलु अयम् एकविंशति गौणमिति तस्मादेव उक्तं। दुःखत्वजातिमत्वं शरीरादिषु नास्ति, तत् कारणत्वं वर्तते। तदेव साधनेष्वपि तदुपचार नाम तत् शब्दप्रयोगः दृष्टः अस्ति। एकविंशति दुःखध्वंस इति शब्दः भाष्ये नास्ति, नवीनवासनया उक्तं, परन्तु टीकायाम् अस्ति इति मन्ये। न एकविंशति शब्दः नास्ति, शरीरादि इत्येव अस्ति, केवलम् आदिशब्दः एव अस्ति। शरीरादि दुःखत्व शरीरादीनाम् इति टीकायाम् अस्ति। किं तद् दुःखत्वं एकविंशति शब्दः मास्तु, वैशेषिकेस्तु स्पष्टतया उच्यते एकविंशति। किमपि मुमुक्षुप्रतिकूलत्वं किमपि कल्पनीयं। दुःखत्वं मोक्षप्रतिकूलत्वं मुमुक्षोः प्रतिकूलतया वेदनीयत्वम्, अन्यथा अन्येषां दुःखत्वव्यवहारो नास्ति। प्रतिकूलतया किमर्थं वेदनीयं? शरीरादिनां मोक्षविरोधित्वमेव मुमुक्षोः मुमुक्षोः अन्येषां प्रतिकूलतया वेदनीयत्वं नास्ति। तत्र शरीरादिषु मुमुक्षोः सुखे विशिष्य नास्ति, तथा नास्ति। मुमुक्षोः स्वरूपतः एव एतत् सर्वं विरोधि शरीरादिकं। सत्यं तदेव वेदना नापेक्षते इति।
सामान्यतः प्रतिकूलतया वेदनीयत्वम् इति यत् दुःखलक्षणं तत् शरीरादिषु वा सुखे वा नास्ति तथा नास्ति शरीरम् एकक्षणं शरीरं तावत् मुमुक्षोः प्रतिकूलतया वेदनीयं नास्ति शरीरे स्थिते किल तत्त्वज्ञानं भवति कस्मिन्नपि मते भवतु तदस्तु कस्मिन्नपि मते भवतु तत्त्वज्ञानं तु अपेक्षितं किल मोक्षः भवति ओ यत्सर्वं मत भो तत्र तु शरीरम् अपेक्षितं वा न वा तत्त्वज्ञानात् वेदनीयम् इति नास्ति दुःखनिवृत्तौ दुःखध्वंसे सम्पादनीये आत्मनः शरीरावच्छेदः प्रतिकूलः इत्येव सत्यं भो शरीरावच्छेदः प्रतिकूल एव तत्र तु अत एव एकविंशतौ अन्तर्भावः कृतः मया उच्यते इदं प्रतिकूलं सर्वदा वेदनीयमिति नास्ति एतत् सर्वं त्यक्तव्यं तावदेव दुःखसम्बन्धित्व अन्यत्र अस्तु तद्विषये सुखेपि वक्तव्यं दुःखसम्बन्धित्वम् अस्ति अनित्यत्वादिना शरीरे इन्द्रियेषु दुःखसम्बन्धित्वं यथा अस्ति तद्वत् तदेव दुःखत्वं किञ्चित् निर्वक्तव्यमिति तदेव दुःखत्वं दुःखसम्बन्धित्व एतद् अन्यतरत् तत्र भाष्यं पश्यन्तु हेयं रुद्रादिषु अवच्छेदकत्वकारणत्वादिन भाष्ये हेयं तस्य निवर्तकम् इत्यस्ति पश्यन्तु सुखं हेयं दुःखम् अनागतम् इति अस्ति योगसूत्रं हेयं दुःखम् अनागतम् इति योगसूत्रमस्ति भवतु अत्र तु आत्यन्तिकनिवर्तकम् इति शब्दः वर्तते अत्यन्तनिवर्तकम् इति निवृत्तौ आत्यन्तिकत्वं निवेशितम् इदं सर्वं चतुर्षु एतासु विधासु अर्थतत्त्वं परिसमाप्यते एतत् सर्वं ज्ञातव्यमस्ति सत्यं दुःखानुषक्तत्वात् एवं सर्वं ज्ञातव्यं मया तु सामान्यतः उक्तं शरीरं तावत् सर्वदा हेयमिति न ज्ञातव्यं तत् पारमार्थिकरीत्या तु शरीरं तु हेयमेव तदेव इतः परं परमतं निराक्रियते अत्यन्त नित्यसुखाभिव्यक्तिः एव मोक्षः इति अन्यैः उच्यते तत्र नित्यसुखाभिव्यक्तिः मोक्षः इत्यत्र तत्र प्रमाणतया इदं वचनमुक्तम् अभयम् अजरम् अमृत्युपदं ब्रह्म क्षेमप्राप्तिः इति तत्र वचनमुक्तं तत्र तात्पर्यटीकायाम् अस्य व्याख्यानं क्रियते अजरम् इति पदं कुतः इत्युक्तौ आदौ अभयमिति पदम् अभयमित्युक्तौ पुनः संसारः नास्ति इति द्योतयितुं संसारभयभावः अत्र इदानीं संसारभय अभावबोधनार्थमत्र अभयशब्दप्रयोगः कृतः दुःखप्रागभावाभावः बुध्यते इति तदुत्तरञ्च अजरम् इति शब्दप्रयोगः अजरम् इत्यस्य कः अर्थः इत्युक्तौ इति कुतः निवेशितम् इति चेत् तत्र वेदान्तिभिः ब्रह्मणः तत्र प्रपञ्चात्मना परिणामः अङ्गीक्रियते ब्रह्मणः प्रपञ्चात्मना यः परिणामः अङ्गीक्रियते स च परिणामः द्विविधः भवितुमर्हति सर्वात्मना परिणामो वा अंशतः परिणामो वा इति विकल्पः कृतः यदि तत्र सर्वात्मना परिणामः इति भवेत् तर्हि पूर्वकल्पीयब्रह्मणः अन्यथाभूतत्वात् तत्र इदानीं ब्रह्मणः अत्र विलयप्रसङ्गः अथवा अवयवनाशेन समवायकारणनाशेन तत्र ब्रह्मणः नाशापत्तिः इति कृत्वा तद्वारणार्थं तत्र अमृत्युपदं क्षम्यताम् अजरपरं तत्र स्थापितं येन तस्य जरणं नास्ति इति द्योतयितुं तत्र अजरपदं तत्र वर्तते तथा च अमृत्युम् इत्यनेन वैनाशिकाः ये बौद्धाः सन्ति बौद्धैः तावत् मोक्षपदार्थः एवं वर्णितः दीपस्य यथा निर्वाणं भवति तथैव चेतसः अपि इदानीं निर्वाणं भवति इति कृत्वा चेतसः निर्वाणमेव मोक्षः इति तैः उपपादितं ज्ञानं तस्य नाशः एव इदानीं मोक्षः इति तैः उपपादितं तद्व्यावृत्त्यर्थम् अत्र अयम् अमृत्युपदम् अत्र उक्तम् अयं यः पदार्थः अस्ति अपवर्गः इति यः पदार्थः सः भावपदार्थः न तु अभावपदार्थः प्रमेयभूतः अस्ति इति कृत्वा तद्व्यावृत्त्यर्थमत्र अमृत्युपदम् इति एवञ्च तादृशक्षेमप्राप्तिः परमक्षेमः परमकल्याणभूतः इदानीं मोक्षः तदवाप्तिः इति अतः एतादृशवचनबलात्
तत्र नित्यसुखाभिव्यक्तिः अपवर्गः इति केषाञ्चित् आक्षेपः अत्र वर्तते। अमृत्यु इत्यनेन नाशरहितत्वम्, अजरणम् इत्यनेन परिणामरहितत्वम् इत्यादिकं कल्याण क्षेमप्राप्तिः इति मोक्षः। तथा च नित्यं ज्ञानमानन्दं ब्रह्म इत्यपि तत्र क्षेमप्राप्तिः, क्षेमस्तु अस्त्येव, सुखं तु अस्त्येव, तस्य संवेदनं तदेव एतदुत्तरं तदेव उच्यते। अतः नित्यं ज्ञानमानन्दं ब्रह्म इत्यादि वचनमपि तत्र वर्तते। तत्र नित्यसुखं नित्यसुखरूपत्वमपि ब्रह्मणः तत्र उक्तमस्ति। अत्र इदानीं विचारः नित्यसुखाभिव्यक्तिः मोक्षः इति भवद्भिः उक्तम्। आत्मनः नित्यसुखाभिव्यक्तिः इति भाष्यकारेण प्रयुक्तम्। आत्मनः इति षष्टिप्रयोगः कथम् उपपद्यते? भेदे अभेदे सति भेदव्याप्यषष्टिप्रयोगः कथम् उपपद्यते इति शङ्कां कृत्वा राहोशिरः इति वद तत्र औपचारिकः एव प्रयोगः इति समाहितम्। एवञ्च तादृशनित्यसुखस्य अभिव्यक्तिः नाम कः पदार्थः इत्युक्तौ संवेदनमेव अत्र अभिव्यक्तिः इत्युक्तं। तच्च यत् संवेदनमस्ति तत्संवेदनं नित्यं वा अनित्यं वा इति इदानीं विचारे अत्र निराकरणं क्रियते। भाष्ये इदानीं तस्य निराकरणं क्रियते। संवेदनं नित्यं वा अनित्यं वा इति। तत्र आदौ नित्यत्वपक्षे तावत् संवेदनं यदि नित्यं स्यात् तर्हि मुक्तसंसारिणोः भेदः न स्यादिति। यतोहि नित्यसुखं संसारिणः अपि अस्ति मुक्तस्यापि अस्ति। तदभिव्यक्तिः अपि सर्वदैव अस्ति इति कृत्वा अभिव्यक्तेः अपि सर्वदा सत्त्वात् नित्यत्वात् भेदः एवं भवितुमर्हति किल। नित्यसुखसंवेदनम् इदानीमपि अस्ति। इदानीं तावत् अनेन कृतस्य धर्माधर्मसञ्चयस्य फलमपि भवति, मुक्तौ तत् नास्ति किल। नित्यसुखसंवेदनेन सह कथं तत् युज्यते? उक्तं भाष्ये अस्ति। भाष्ये तद् अग्रे धर्ममादाय एव इदानीं विचारः कृतः। संवेदनस्य अभिव्यञ्जकं किं, नित्यत्वे संवेदनस्य अभिव्यञ्जकं किम् इति इदानीम् इतः परं शङ्का क्रियते। संवेदनस्य नित्यत्वे इदानीं मुक्तसंसारिणोः अभेदप्रसङ्गः अविशेषप्रसङ्गः इति उक्तं। तत्र इदानीं यदि संवेदनमपि नित्यं स्यात् तर्हि तं प्रति इदानीम् अभिव्यञ्जकं किं, तं प्रति किं कारणं? तादृश अविशेषपरिहारार्थं कश्चन यत्नस्तु कर्तव्यः। तदत्र कस्य न संवेदनस्य नित्यत्वं यदा स्वीकृतं तदा मुक्तसंसारिणोः तु अविशेषप्रसङ्गस्तु अस्ति। परन्तु अभिव्यञ्जकं किम् इति न प्रश्नः। संवेदनस्य नित्यत्वं सत्यं अनित्यत्वपक्षे तु अङ्गीकर्तुं शक्यते। एवम् अविशेषप्रसङ्गः इत्येव अत्र दोषः नित्यत्वपक्षे। एवं तर्हि धर्मस्य हेतुवचनं। धर्मस्य हेतुवचनं। अतः नित्यत्वपक्षे अभिव्यञ्जकस्य पुनः अभिव्यक्तिप्रश्नः नैव भवति इति। हेतुप्रश्नः नैव भवति। अभिव्यञ्जकस्य नित्यत्वे हेतुः किमर्थः? नित्यत्वादेव अन्यच्च धर्माधर्मफलयोः सुखदुःखयोः नियतग्रहणमपि स्यात् इति न साहचर्यं नियतं गृह्येत इत्यपि तत्र दोषः उक्तः। अतः तत्र कथं तत् नाम धर्माधर्मयोः फलमस्ति सुखदुःखे, तयोः नित्यतया विद्यमानत्वात् तस्य ज्ञातेकसत्वात् तत्र तस्य धर्माधर्मयोः फले सुखदुःखे तयोः साहचर्यं नियतसाहचर्यं गृह्येत इत्युक्ते साहचर्येण उपलब्धिः स्यादिति। नाम उभयोरपि इदानीं नित्यत्वात् उभयोरपि सत्ता अस्ति तत्र दुःखस्य तथा च सुखस्य। दुःखस्य कथं नित्यत्वं केन उक्तं? दुःखस्य न तत् कारणीभूतस्य धर्मस्य इदानीं तत् सम्मिश्रित दुःखस्य तु नित्यत्वं तथा नास्ति। तदेव मया उक्तं। तदेव संसारावस्थायां सुखस्य संवेदनं दुःखमपि तत्र अनुभूयते इति कृत्वा उभयोः इदानीं
संसारावस्थायां नियत सहचर्येण ग्रहणं स्यात्। एवं स्यात्। यदि सुखसंवेदनं संसारदशायां स्वीक्रियते, संसारदशायां दुःखसंवेदनं तु वारयितुं न शक्यते। तर्हि नित्यसुखसंवेदनं दुःखसंवेदनेन सह अपि भवति इत्युच्यमाने मोक्षेऽपि अस्तु। न तद् मोक्षे तु दुःखं तु नास्ति किल, मोक्षे तु दुःखं नास्ति। दुःखसहचरितत्वं नित्यानन्दसंवेदनस्य यदि स्यात्। भवता तु यदि यः प्रश्नः क्रियते तत्र विपक्षे बाधकं नास्ति। भवता एवं प्रश्नः क्रियते दुःखसाहचर्यम् अङ्गीकारे संसारे यदि दुःखसाहचर्यं स्वीक्रियते नित्यस्य आनन्दस्य अभिव्यक्तौ नित्यस्य आनन्दस्य अभिव्यक्तिः यदि दुःखसंवेदनसहचरिता स्यात् तर्हि मोक्षेऽपि तथा स्यात् इति प्रश्नः क्रियते। अत्र हेतुः कः? सहचरितत्वे हेतुः विरोधाभाव एव। परन्तु दुःखस्य सामग्री नास्ति इति वारयितुं दुःखं तु नास्ति, न नियतत्वं तु नास्ति। यदा तु सुखसंवेदनं भवति तदा दुःखसंवेदनं न भवति इत्यनुभवः। तयोः युगपत् साहचर्यं तस्मादेव आपाद्यते। सुखसंवेदनस्य नित्यत्वे सुखसंवेदनं तेनैव सह स्यात् इदं च नानुभाविकम् इति आपादने नित्यसुखस्य संवेदनं तु अनुवर्तते, नित्यत्वादेव अनुवर्तते। तेन सह दुःखसाहचर्यम् इदं बाधितमस्ति, उभयं बाधितं। अस्माकम् अनुभवो नास्ति एवं। अतः इति नित्यत्वपक्षः तत्र निराकृतः। अनित्यत्वपक्षे, संवेदनस्य अनित्यत्वपक्षे तर्हि तत्र तस्य जनकं किञ्चित् वक्तव्यं। तस्य जनकं किम् इत्युक्तौ आत्मनस्संयोगः एव तत्र जनकः इति उच्यते। तर्हि आत्मनस्संयोगः जनकः इति चेत् तत्र वार्तिके एवं तत्र उक्तं द्रव्यगुणादीनाम् उत्पादकः यः संयोगः सः सापेक्षः एव जनकः दृष्टः, निरपेक्षः संयोगः न जनकः भवितुमर्हति। अतः आत्मनस्संयोगस्य सहकारी किञ्चित् अपेक्षते, सहकारिणम् अपेक्षे एव सः कार्यं जनयति। तर्हि तत् किं सहकारी इति चेत् विषयः एव अस्ति। अतः विषयसहकारेण एव सः कार्यं जनयति इति चेत् अतः नित्यसुखं वर्तते विषयः, तत्सहकारेणैव तत्र इदानीं संवेदनं भवितुमर्हति इति चेत् तर्हि रूपादिज्ञानमपि रूपरूपविषयस्य सद्भावात् विषयसहकारेण इन्द्रिय नाम चक्षुसन्निकर्षादिविनैव तत्र किं स्यात् प्रत्यक्षं स्यात् इति आपादितम्। अतः तादृश केवल विषयमात्रस्य तत्र सहकारित्वं वक्तुं न शक्यते, सहकार्यन्तरं किञ्चित् अपेक्षते अवश्यं। तत् किं सहकारी इत्युक्तौ धर्मः एव अत्र सहकारी भवति। अतः धर्मसहकारेण अत्र धर्मस्य हेतुवचनम् इति, अथ तत्सहकारेण अत्र संवेदनं भवति इति। तर्हि सः यः धर्मः, सः धर्मः कथम् उत्पद्यते इत्युक्तौ योगसमाधिजः सः धर्मः भवति। योगसमाधिजः धर्मः तादृशधर्मेण च संवेदनम् उत्पद्यते इति। तर्हि तन्नाशे नाम योगसमाधिनाशात् अस्य नाशः, धर्मादीनां नाशः, धर्मनाशः, तन्नाशेन च कार्यनाशः इति कृत्वा अपवर्गस्य आत्यन्तिकत्वं व्याहन्येत। अपवर्गस्य आत्यन्तिकत्वं भवता वक्तुं न शक्यते। अतः अनित्यत्वपक्षे अयमपि दोषः, अनित्यत्वपक्षे अयं दोषः भवति इति। तत्र इदानीम् इच्छया भवति, इच्छा सहकारस्य इच्छा सहकार अन्त्ये अस्ति, अन्त्ये अस्ति इति तत्र इतः परमुच्यते। तत्र एवं कल्पयामः, पूर्वं भवता आपादितं मुक्तसंसारिणोः इदानीम् अविशेषप्रसङ्गः इति भवता आपादितं। सः अविशेषः अस्माभिः एवं वार्यते, संसारावस्थायां शरीरं प्रतिबन्धकम् इति स्वीक्रियते। शरीरं प्रतिबन्धकम् इति कृत्वा इदानीं नित्यसुखाभिव्यक्तिः नास्ति, प्रतिबन्धकाभावे च तद्भवति इति। तत्र आक्षेपः क्रियते, शरीरं तु उपभोगसाधनं भवति, शरीरम् उपभोगसाधनमित्येव दृष्टमस्ति। अतः तस्य प्रतिबन्धकत्वं तु भवता कथमपि अत्र कल्पयितुं न शक्यते। अतः शरीरं तादृश संवेदनप्रतिबन्धकमेव न तु संवेदनजनकमेव न तु प्रतिबन्धकं भवितुमर्हति इति। तत्साधनस्य तत्प्रतिबन्धकत्वायोगात्, तत्साधनस्य प्रतिबन्धकत्व अयोगादिति। तत्र इदानीं यः धर्मः स्वीकृतः सः धर्मः नित्यः भवतु, नाम तस्य जन्यत्वे खलु भवता उक्तं धर्मनाशेन तत्र धर्मस्य उत्पत्तिमत्वेपि तस्य नाशः मास्तु, तस्य नाशः नास्ति इति कृत्वा इदानीं संवेदनस्य नाशः नास्ति
इति चेत् तत्र व्याप्तिः वर्तते उत्पत्तिमतः भावस्य नाशावश्यं भावनियमा तस्य धर्मस्य उत्पत्तिमत्वे अवश्यं तस्य नाशः अङ्गीकर्तव्यः एव इति कृत्वा अनित्यत्वम् आपद्यते एव अपवर्गस्य अनित्यत्वम् आपद्यते एव इति। अनन्तरं यदि अपवर्गः धर्मजन्यः तर्हि अनित्यः एव भवेत्। एवं धर्मसाध्य स्वर्गादिवत् धर्मः धर्मेण संवेदनं भवति धर्मसहकृत आत्मनस्संयोगेन संवेदनं भवति अतः तज्जन्यत्वे तावत् उत्पत्तिमत्वे तावत् तस्य नाशः अवश्यं भवति इति कृत्वा भावत्वे च उत्पत्तिमतः भावस्य नाशावश्यं भावनियमात् तस्य नाशः भवेत् अतः आत्यन्तिकत्वं तत्र उपपादयितुं न शक्यते। एवं यथा तदेव उक्तम्। एवं यथा इदानीम् अपूर्वस्थले अन्तिम कार्येण इदानीं पूर्वोत्पन्न अपूर्वस्य नाम अङ्गापूर्वाणां नाशः यथा भवति तथा एतादृशधर्मस्य तत्कार्येण तस्य नाशः भवितुमर्हति इति। तथा च अदृष्टं लोक अदृष्टं किञ्चित् भवति। सिद्धान्ते दुःखध्वंसस्य धर्मजन्यत्वं नेष्यते वा? आत्यन्तिकदुःखध्वंसस्य धर्मजन्यत्वं नेष्यते। धर्मः नास्त्येव परन्तु तत्त्वज्ञानजन्यत्वं तत्र धर्मविशेषप्रसूतादिवैशेषिकसूत्रमस्ति। धर्मविशेषप्रसूतात् ज्ञानात् प्रयोजकत्वमस्ति। ज्ञानं तावत् धर्मविशेषप्रसूतमेव। भावत्वं नास्ति इति कृत्वा अपि वारयितुं शक्यते। कथञ्चित् धर्मस्य प्रयोजकत्वम् अस्ति चेदपि तस्य अभावरूपत्वात् पुनः तस्य नाशः नापेक्षते। उत्पत्तिवत्वं तु अस्ति एव परन्तु धर्मप्रयोज्यत्वम् अस्ति कथञ्चित् नाम परम्परा प्रयोज्यत्वम् अस्ति चेदपि अनित्यत्वापत्तिस्तु नास्ति अभावरूपत्वात्। अन्यथा सिद्धमित्यपि वक्तुं शक्यते। ज्ञानं प्रति धर्मस्य ज्ञानस्यैव जनकत्वम् उक्तं। दुःखध्वंसः अस्ति किल दुःखध्वंसांशे अस्य किं प्रयोजकत्वं नास्ति विशेषणांशे एव दुःखप्रागभाव असामानाधिकरण्या सम्पादने असमानकालिकत्वांशे वा न स्वसमानाधिकरण दुःखप्रागभाव असमानकालीन धर्मस्य आत्यन्तिकत्वांशे धर्मस्य प्रयोजकत्वम्। यदा दुःखध्वंसस्तु सर्वदा भवत्येव। अतः अदृष्ट अतिक्रमः भवति इति शङ्का कृता। यत् कारणीभूतं धर्मः यः अस्ति धर्मस्यापि इदानीं नित्यत्वमस्तु इति शङ्कायाम् अदृष्टस्य अतिक्रमः भवति। तत्र इदानीं शङ्का क्रियते नाम अपवर्गेपि मोक्षेपि इदानीम् इन्द्रियं तज्जनकीभूत इन्द्रियं वा शरीरं वा यदस्ति तदपि नित्यं भवतु तस्यापि नाशः मास्तु इति शङ्कायां न तत्र शरीरस्य कथं नित्यत्वं भवितुमर्हति शरीरं तु अनित्यमस्ति उत्पत्तिमतः शरीरस्य अपवर्गे कथञ्चिदपि तत्र किं नित्यत्वं न सम्भवति इति चेत् तर्हि नित्यसुखस्यापि सममेतत् इति अत्र प्रमाणं नास्ति इति उच्यते। नित्यशरीरे किञ्चित् प्रमाणं नास्ति चेत् तर्हि नित्यसुखेपि किञित् प्रमाणं नास्ति। अतः तादृश नित्यशरीरादिकल्पना इदानीं भवतां मते स्यात् यतोहि शरीरेण विना सुखं न भवति इति कृत्वा तादृशशरीरम् अपि कल्पनीयमिति कृत्वा भवन्मते आत्मस्य ऐकात्म्यसिद्धान्तभङ्गः भवति इति आपादितम्। अतः दृष्टातिक्रमः अपि अत्र भवतां मते आपाद्यते। सिद्धान्तभङ्गो भवति इत्युक्ते अद्वैतिनां पूर्वपक्षः। एवमेवम् अद्वैतिनः पूर्वपक्षः। शरीरमपि तत्र कल्पनीयं भवता नाम नित्यसुखमपि कल्पनीयं तज्जनकीभूतशरीरमपि तत्र कल्पनीयमिति कृत्वा ऐकात्म्यभङ्गः ऐकात्म्यसिद्धान्तभङ्गः। टीकायां वेदान्ति शब्दः एव अस्ति। वेदान्ति इत्येव शब्दः एव अस्ति। सूत्रकारेण अद्वैतवादः अनूदितो वा इति स्वसिद्धान्ते एव उक्तः सूत्रकारेण अत्यन्तविमोक्षः अपवर्गः इत्येव उक्तं परन्तु सूत्रकारेण नानूदितं परन्तु सूत्रकारेण अद्वैतवादः खण्डनाय अनूदितः भाष्यकारेण अनूदितमस्ति। इदं वाक्यं तु भाष्ये किल अस्ति भाष्ये किल इदं वाक्यमस्ति अभयम् अजरम् अमृत्युपदं क्षेमप्राप्तिः ब्रह्मक्षेमप्राप्तिः इति अमृत्युपदम् इति कुत्र अस्ति वेदान्तपदम् एतादृश श्रुतिवाक्यं नित्यम् आनन्दं
इति अस्ति वा कुत्र वेद तद् मया किञ्चित् नित्यमिति अन्यस्मात् गृहीतं स्यात् आनन्दमिति आनन्दम् इति पठितं किल तथा मया तु न दृष्टं तथा भवेत् नित्यं ज्ञानम् अनन्तम् इति एकं वाक्यं नित्यमिति अन्यस्मात् गृहीतम् अस्माभिः आरम्भकाले मीमांसा पठनकाले आग्रहं यत्किमपि वाक्यम् अरुणया पिङ्गाक्ष्या एकहायन्या वाक्यं आनुपूर्वं शतपथब्राह्मणे अस्ति इत्युच्यते यत्किमपि न ज्ञायते चेत् शतपथब्राह्मणे यावत्पर्यन्तं शतपथब्राह्मणज्ञः नागच्छति तावत्पर्यन्तं चलति। अस्तु अतः इदानीं तर्हि किं प्रमाणं भवितुमर्हति इत्युक्तौ प्रेक्षावतां तत्र नित्यसुखे प्रवृत्तिः दृश्यते नित्यसुखे यस्मात् प्रेक्षावतां प्रवृत्तिः अस्ति अतः प्रवृत्तिरेव तत्र प्रमाणं भवतु अतः प्रवृत्तिमत्वादेव अत्र इदानीं नित्यसुखस्य वा तस्य उपदेशः वा मोक्षोपदेशः वा युज्यते किं प्रवृत्तिमत्वमेव प्रमाणं प्रवृत्तिः एव प्रवृत्तिः यदि नित्यसुखं न स्यात् तर्हि नित्यसुख आप्त्यर्थं या प्रवृत्तिः प्रेक्षावतां सा नोपपद्येत इदानीमेव सुखमस्ति इदानीं नित्यसुखावाप्त्यर्थं प्रवृत्तिः मुमुक्षोः इति तु सिद्धं वा सिद्धमेव इदानीं तु अस्माकं सुखमस्ति एव अनित्यं सुखमस्ति न दुःखात्यन्तविमोक्षाय प्रवृत्तिः इत्यपि घटते तद् अनन्तरम् उच्यते पूर्वपक्षः पूर्वपक्षः किल लोके जनाः सुखार्थं प्रवर्तन्ते सुखं तावत् अनित्यं दृष्टमत्र तद्व्यतिरिक्तम् अनित्यसुखस्य इदानीं सद्भावात् तादृशविलक्षणं किञ्चित् यदा प्रवृत्तिः भवति अतः तादृशप्रवृत्तिरेव तत्र प्रमाणं भवति इति नाम इयं या प्रवृत्तिः सा अनर्थिका न भवति प्रेक्षावत् प्रवृत्तित्वादेव इयं प्रवृत्तिः न अनर्थिका इयं प्रवृत्तिः नित्यसुखार्था संसारी प्रवृत्तित्वात् संसारी शब्दस्य अर्थवर्णनं कुर्वन्तु अन्यस्मिन् विषये उक्तम् आचार्य इष्टाधिगमार्थः तदनन्तरं भाष्ये एवम् उक्तमस्ति इष्टाधिगमार्थः प्रवृत्तिरिचेन्न अनिष्टपरमार्थत्वात् एवम् इति उक्तं संसारी प्रवृत्तित्वात् हेतुः पर्याप्तो नास्ति अर्थापत्तिश्चेत् क्लेशो नास्ति अनुमानं वक्तुं क्लेशः मया तदर्थमेव उक्तं संसारी इत्यस्य तावान् अर्थः स्वीकर्तव्यः संसारी इदानीं संसारी संसारनिवृत्तिकामश्च तदेव संसारनिवृत्ति तत्र संसारी शब्देन वैराग्य तत्र वैराग्यविशिष्टः संसारनिवर्तकप्रवृत्तिविषयत्वात् तदेव निवृत्तिकामस्य प्रवृत्तिविषयत्वात् विरक्तसंसारी अत्र विवक्षितः संसारनिवृत्तिकामप्रवृत्तिविषयत्वात् संसारी नाम मादृशः अस्मादृशः संसारी न यस्तावत् अत्यन्तं दुःखम् अनुभवन् दुःखात् विरामम् इच्छति सः एवं तत्र इष्टादिगमः तत्र इदानीम् अर्थान्तरम् उच्यते तत्र अनिष्ट अपगमः अपि तत्र इदानीं तस्य अनिष्ट अपगमार्थत्वमपि तस्य वक्तुं शक्यते अतः मोक्षः अपवर्गः यः अस्ति न उपदेशः वा प्रवृत्तिः वा या अस्ति तत् अनिष्ट अपगमार्थतया अपि तदुपपादयितुं शक्यते इति यतोहि यदि इष्ट अधिगमार्थं यदि प्रवृत्तिः स्यात् इष्टं च अनिष्टमिश्रितमस्ति यथा इदानीं तत्र वार्तिककारेण उक्तं विषसम्पृक्तम् अन्नमस्ति विषस्य विषं हातुं विषसम्पृक्त अन्नमपि इदानीं जहाति इति कृत्वा तत्र अतः तत्र इष्ट अनिष्टयोः मिश्रितत्वात् तत्र अनिष्टं जहातुं सः इष्टमपि तत्र कदाचित् त्यजेत् हातुम् इष्टं हातुं तत्र अनिष्टं हातुम् इष्टमपि कदाचित् तत्र अनिष्टहानाय घटमानः इष्टमपि जहाति इति अनिष्टत्यागे इदानीं सः प्रवृत्तः अस्ति तत्र विषमिश्रितान्नभक्षणम् इति तत्र उदाहृतम् अतः विषं हातुं तत्र विषमिश्रित अन्नमपि इदानीं तत्र जहाति इति कृत्वा तत्र विवेकः तस्य नास्ति अविवेकात् इति भाष्यकारेण उक्तम् अतः विवेकाभावात् तत्र नित्यसुखं तत्र अपवर्गः इति वक्तुं न शक्यते इति तत्र च एकः मध्ये प्रश्नः अस्ति यदा तु सुखविषये चिन्तनं क्रियते नैयायिकैः तदानीं शरीरं विना सुखं न उत्पत्तुमर्हति इत्यादि विचाराः भवन्ति परन्तु वेदान्तिमतं च स्वरूपसुखं किञ्चित् अन्यादिशमेव स्वीक्रियते
तद्विषये किमपि भाष्यकारैर्वा न तदादौ एव अत्र वार्तिककारेण प्रतिज्ञाया आरब्धं गुणगुणिनोः अत्र भेदः अस्ति नाम स्वरूपभूतसुखम् इत्यादिकं तु नैव अङ्गीक्रियते गुणगुणिनोः नास्ति इति उक्तवान् केवलं गुणगुणिनोः भेदः अपेक्षते इति एकेन वाक्येन उक्त्वा एव तद् अभ्युपेत्येव अत्र खण्डनम् आरब्धम् सुखं मास्तु परन्तु तद्वृत्तिसुखमपि कुतो नाङ्गीक्रियते आत्मनि वृत्तिस्थाने इदानीं जन्यः गुणः जन्यं मास्तु वृत्तिसुखं चेत् तर्हि तद् जन्यमेव भवति वृत्ति इत्यादि शब्दः न्यायशास्त्रे जन्यम् इति नार्थः तत्र वर्तते विद्यमानम् आत्मनि विद्यमानं सुखं भवतु तन्निष्ठम् आत्मनि विद्यमानं सुखं तु अस्ति किल इदानीम् अस्ति किल प्रकृते इदानीं तादृश आत्मवृत्तिसुखमेव स्वीकृतं नित्यं भवतु इति पृच्छति नित्यं तु नास्ति मम प्रश्नः आसीत् यदा तु सुखविचारः क्रियते सुखभेदः एव नास्ति इति तु दूषणं न दृश्यते केवलं सुखं यदा चिन्तयामः गुणगुणिनो भेदः अपेक्षते इति विचारः क्रियते वृत्तिसुखम् एवं सुखं तावत् प्रकाशाव्यभिचरितसत्ताकं सुखं चेत् ज्ञायेत न ज्ञायते इति तु नास्ति अतः नित्यं सुखं नास्ति लोके इदानीम् अस्माकं सुखं परन्तु ज्ञातैकसत्ताकत्वं नैयायिकमते नास्ति सुखस्य उत्पत्तिक्षणे तन्न प्रकाशते न सुखं चेत् ज्ञायते किल ज्ञायते अवश्यं ज्ञायते तावदेव मया उच्यते सर्वदा ज्ञातसत्ताकत्वं वर्तते इति अज्ञातसत्ता वर्तते मया सुखव्यक्तौ सुखव्यक्तिः काचन न ज्ञायते इति नास्ति तदेव मया उच्यते परन्तु अज्ञातमपि सुखं वर्तते इति तु स्वीकर्तव्यम् उत्पत्तिक्षणे अज्ञातमेव उत्पत्तिक्षणे यदा नित्यप्रकाशकः कश्चित् तत्र जागरूकः अस्ति चेत् भवति नो चेत् नास्ति उत्पन्नं द्रव्यम् इति द्रव्यविषये उच्यते तथा सुखविषयकज्ञानम् उत्पत्त्यर्थं सन्निकर्षः अपेक्षते तथा नास्ति सन्निकर्षघटितसामग्री वक्तव्या सुखोत्पत्तिः विषयकारणत्वं स्वीकृतं च तत्र सत्यं तद् एवं वक्तव्यं प्रकाशिकायाम् एवमस्ति ज्ञानस्यापि नास्ति ज्ञानस्य उत्पत्तिक्षणे प्रकाशः सत्यं प्रकाशिकायां वाक्यमस्ति सुखस्य किं लक्षणम् उक्तं सुखीति अनुव्यवसायगम्यत्वं सुखस्य दीपिकायां वा प्रकाशिकायामस्ति सर्वेषाम् अनुकूलतया वेदनीयम् इति अस्ति किल किं नाम सुखत्वम् इति अनुव्यवसायगम्यत्वम् इत्येव अतः तत्र सुखं चेत् प्रत्यक्षीक्रियते अवश्यं प्रत्यक्षीक्रियते सः नियमः अस्ति अतः प्रवृत्तिः तत्र प्रमाणम् इति वक्तुं न शक्यते तथा च अत्र रागः यः अस्ति तादृशनित्यसुखार्थं यः रागः सः रागः अपि इदानीम् उपपादयितुं न शक्यते नित्यसुखाभिव्यक्त्यर्थं रागः इति तत्र रागः मोक्षप्रतिबन्धकः एव अस्ति बन्धनसमानख्यातो हि रागः इदानीं तत्र द्वेषेण अत्र अनिष्टं हातुम् इच्छति सः तत्र द्वेषः अपि इदानीं किं भवति तत्र बन्धनसमाख्यातः अस्ति इति कृत्वा रागः द्वेषः यतो उभोपि तत्र बन्धनमेव अत्र उद्बोधयति उपोद्बलयति न तु तत्र अपवर्गं सः इति कृत्वा बन्धनमेव सम्पादयति बन्धनमेव सम्पादयति अतः रागः वा तथा च द्वेषः वा यः अस्ति तेन सह प्रवृत्तः अपि इदानीं तत्र अपवर्गसाधनं तद् न भवति इति कृत्वा ज्ञाने कामना अस्ति न तु अपवर्गे रागः अस्ति तदुत्तरं ज्ञानं जातं चेत् ज्ञानोत्तरं तु सर्वेषां ध्वंसः ज्ञानेन ध्वंसस्तु अङ्गीक्रियते मया तदेव उक्तं ज्ञानपर्यन्तं तु इदं सर्वं त्यक्तुं न शक्यते कस्मिन् विषये रागः क्रियते कस्मिन् विषये शरीरस्य अपेक्षा इन्द्रियाणाम् अपेक्षा इति तु द्रष्टव्यं भवतु एवं न तस्य कृते साध्यत्वं नास्ति तत् साधने एव प्रवृत्तिः भवति तत्त्वज्ञाने साधने साधने भूत तत्त्वज्ञाने एव इदानीं प्रवृत्तिः तादृशज्ञानसाधने एव प्रवृत्तिः भवतु रागः भवतु तेन किं परन्तु साक्षात् तत्त्व दुःखध्वंसे भवति वा न रागः तत्र न अत्र इदानीं रागः स्वीकृतः नित्यसुखविषयकरागः नित्यसुख तेषां प्रश्नस्तु विद्यते तत्र किं भवति नित्यसुखाभिव्यक्तौ रागः कारणम् इत्युक्तौ रागस्तु बन्धनसमाख्यातः इति भाष्ये उक्तमस्ति
तेन कथं तत्र नित्यसुखाभिव्यक्तिः भवितुमर्हति इति। परन्तु दुःखध्वंसे रागं विना तत्त्वज्ञानेपि कोऽपि जनः न प्रवर्तते किल। यदि तत्त्वज्ञानपर्यन्तं भवन्तः गच्छन्ति अत्र नित्यसुखाभिव्यक्त्यर्थमपि तत्त्वज्ञानम् अपेक्षते इति तत्रापि प्रवृत्तिः समाना एव। लोके संसारावस्थायां सुखज्ञानम् इच्छापूर्वकं सुखज्ञानम् इच्छापूर्वकमिति लोके दृष्टमस्ति। तर्हि मोक्षे यदि नित्यसुखज्ञानं भवति चेत् तर्हि तद् इच्छापूर्वम् इति कृत्वा तत् पूर्वत्वेन इच्छा सिद्ध्यति। तत्तु पुनः बन्धनमेव। अयमस्ति ज्ञानं कुतः इच्छापूर्वं? ज्ञानम् इच्छापूर्वं कुतः भवति? केवलं ज्ञानं। सुखज्ञानार्थ इच्छापूर्वकं कुतः सुखज्ञानं? तत्र एवं भवितुमर्हति। श्रूयताम् एवं भवितुमर्हति। मम एवं भाति अत्र तत्त्वज्ञानार्थं रागः भवति, तत्फलं मोक्षः, मोक्षार्थमपि रागः भवति। अत्र रागशब्देन उच्यमानः रागः अन्यः प्रवृत्तिसाधनो धर्माधर्मो प्रवृत्तिशब्देन उक्तौ इति आरम्भे उच्यते किल। तद्वत् रागद्वेषमोहाः इति आरब्धवान्। एतत् सर्वं लौकिक रागविषयकं वर्तते। तर्हि अस्तु, रागस्तु राग एव। रागः नाम पदार्थः एक एव। इच्छा इत्येव। इदानीं प्रश्नः भवितुमर्हति, नित्यसुखाभिव्यक्तौ यो रागः इच्छा सः रागः कुतः मोक्षरागतुल्यः न भवति? प्रश्नः इदानीमपि कर्तुं शक्यते किल। मोक्षे यो रागः स रागः एतत् तुल्यः कुतः न भवति इति चेत् एवं दुःखध्वंसे यो रागः चेत् अनेन रागेण प्रवृत्तिर्भवति। मोक्षे यो रागः भवति तेन रागेण प्रवृत्तिर्न भवति। तेन मोक्षसाधने तत्त्वज्ञाने भवति। तत्त्वज्ञाने तु प्रवृत्तिर्नास्ति। तत्त्वज्ञानसाधने प्रवृत्तिर्भवति। साक्षात् तत्त्वज्ञानेपि पुरुषार्थत्वं मोक्षसाधनत्वात् किल वक्तव्यं। फलेच्छामादाय उपायेच्छा तत्त्वज्ञाने वा या स्थितिः नैयायिकमते सा स्थितिः अत्रापि वक्तुं शक्यते। तुल्या एव अस्ति। इदानीं दुःखध्वंसे रागः तत्साधने तत्त्वज्ञाने प्रवृत्तिः इत्युक्ते तत्त्वज्ञानसाधने प्रवृत्तिः, श्रवणादिषु प्रवृत्तिः इति वक्तुं शक्यते। तद्वदेव अत्रापि सुखाभिव्यक्त्यर्थं नित्यसुखाभिव्यक्तौ तद् सापि समाना स्थितिः भवति। न एवं भवेद्वाचार्य। इदानीं न्यायमते तावत् दुःखध्वंसः अस्ति, सः अनन्तः अस्ति। परन्तु भवतां नित्यसुखस्य अभिव्यक्तिः अनित्या इति अनित्यत्वपक्षे इदानीं विचारः चलति। तर्हि सः अनित्याया नित्यसुखाभिव्यक्तिः, तदर्थम् इच्छायाः अपि अनुवृत्तिः अपेक्षते। इच्छायाः अनुवृत्तिः तर्हि अपवर्गेपि इच्छा अङ्गीकर्तव्या भवति। प्रश्नः युज्यते अत्र रागेण तावत् बन्धनं भवति इत्युक्तौ तत्रापि रागेण बन्धनं भवत्येव। ममापि तथैव भाति। न तत्र तु पुनः रागस्य अपेक्षा नास्ति। दुःखध्वंसः एकदा जातश्चेत् पुनः रागस्य अपेक्षा नास्ति, चिरं तिष्ठति इति कृत्वा। अत्र तु मोक्षत्वपक्षे नित्यसुखाभिव्यक्तौ एकवारं रागो जातश्चेत् नित्यसुखाभिव्यक्तिः जाता चेत् पुनः रागः न अभिव्यक्तिः अनित्या अस्ति। अभिव्यक्तिः अनित्या चेत् क्लेशः अस्ति। अनित्यः इत्यस्य अयमर्थः जन्यते इत्यर्थः। सत्यं। तर्हि जननोत्तरं पुनः नाशः पुनः उत्पत्तिः इति अवश्यम् अपेक्षते। अन्यथा नित्यसुखस्य अभिव्यक्तिः अनित्य इत्युक्तौ तत्र सन्तानम् अपेक्षते। तत् सन्तानेन विना जन्यस्य भावस्य नित्यत्वं पृथक् नाम ध्वंस अप्रतियोगित्वं कल्पनीयं पुनः। महेश्वर तथा नास्ति। नित्यसुखाभिव्यक्तौ एकवारं रागः जातश्चेत् पुनः पुनः प्रतिदिनं रागः इति न तथा अपेक्षते। अनित्यत्वपक्षे अपेक्षते एव आचार्य। रागेण ध्वंसस्य यथा ध्वंसाप्रतियोगित्वं तथा नास्ति। अस्यापि प्रकल्प्य वक्तव्यं। तथा नास्ति। ध्वंसस्य दुःखध्वंसस्य नित्यसुखाभिव्यक्तेश्च एकैव रीतिः। तेषां प्रश्नस्तु युक्तः इति मम भाति। यतः एकवारं रागो जातश्चेत् नित्यसुखाभिव्यक्तौ पुनः तदर्थं कार्यं करोति, प्रवर्तते, तत्त्वज्ञानं न अपगच्छति वा? रागो न अपगच्छति वा? किमर्थं भो विषयसिद्धौ रागः तिष्ठति वा? विषये सिद्धे न विषयः नैव सिद्ध्यति इति नाम अभिव्यक्तिः
सः नाशयोग्यश्चेत् पुनः रागस्य अपेक्षा भवत्येव सः नाशयोग्यश्चेदपि एकवारं नित्यसुखाभिव्यक्तिर्जाता चेत् भवति अभिव्यक्तं सुखं तु तथैव तिष्ठति तत् कल्पनीयमिति अभिव्यक्तिः अभिव्यक्तेः अनित्यत्वात् कथं तथैव तिष्ठति अभिव्यक्तं सुखं तिष्ठतु अभिव्यक्तिरनित्या किल तर्हि अभिव्यक्तौ यावत्पर्यन्तं प्रतियोगित्वं न नास्ति अभिव्यक्तिः अनित्या इति अभिव्यक्तिः अनित्या इति नोच्यते अनित्य इति पक्षः अभिव्यक्तिर्जन्या इत्युच्यते तर्हि सत्यं जन्या इत्यस्य अनित्या चेत् पुनः पुनः अभिव्यक्तिः अपेक्षिता जन्या चेत् तत्र अभिव्यक्तिः पुनः नापेक्ष्यते इत्यर्थः तदनन्तरं स्थास्यति तदेव ध्वंसाप्रतियोगित्वं प्रकल्प्य इत्येव भावस्यापि जन्यस्य जन्यत्वमेव उच्यते अनित्यशब्दस्य भावस्यापि जन्यस्य तर्हि पूर्वं यदा प्रकल्प्य पूर्वतने पूर्वभाष्यस्य विरोधः भवेत् नाम उत्पत्तिमतः भावस्य नाशावश्यं भावनियम इत्यादि सिद्धान्तभाष्यं किल पूर्वपक्षिणः अभिप्रायः कः नित्यसुखाभिव्यक्तिः जन्या इत्युक्तौ एकवारं जन्यते चेत् पुनः न नश्यति तथैव तिष्ठति अभिप्रायः तथा कुत्रापि वक्तुं शक्यते वा वयं सामान्यनियमः जातस्य हि ध्रुवमस्ति सामान्यनियमः अभिव्यक्तेः नित्यत्वम् इष्टमस्ति अतः अभिव्यक्तेः नित्यत्वम् इष्टमेव अस्ति तत्र आविर्भावः तत्र पश्यन्तु अस्माकं वेदान्ते एते भवतां वेदान्ते सर्वत्रापि आविर्भावः इति अस्माभिः उच्यते आविर्भावः जातश्चेत् अविद्यातिरोधानाभिप्रायेण उच्यते सत्यं भो अविद्यातिरोधानाभिप्रायेण उच्यते आविर्भावः जातः इति प्रयोगः इति मन्यते सत्यम् अविद्यातिरोभावः अस्माभिः स्वीक्रियते परन्तु अयम् आविर्भावः एकवारं जातश्चेत् पुनः तु वेदान्ते मते वेदान्तिनां मते तु सदैव नीयते व्यक्तिम् असतः सम्भवः कुतः इत्यस्ति किं मतं नास्ति तत्र नास्ति त्रिविधवेदान्तपक्षेष्वपि किं मतमनुमोदितमिति शास्त्रदीपिकायाम् एकम् अन्ते अस्ति शास्त्रदीपिकायाम् एकं मतमनुमोदितं मतद्वयम् अस्ति अत्र मोक्ष आनन्दाविर्भावपक्षः अस्ति एवं खलु एवं तु अस्तु तस्य वचनं तु न श्रोतव्यं शीघ्रं समापयतु भोक्तव्यम् इति अतः प्रवृत्तिः तत्र नियामिका न भवितुमर्हति इति अत्र उपसंहारः क्रियते यः अपवृज्यते सः अपवर्गः कः अपवृज्यते इत्युक्तौ आत्मा एव अपवृज्यते अत्र अपवृत्तिः एव अपवृत्तिः अत्र अपवर्गः इति उच्यते एवञ्च तादृश अपवर्गः यः अस्ति तादृशदुःखादिना अपवर्गः अपवृत्तिः भवति इत्येव अत्र अपवर्गपदार्थः भाष्यकारेण निरूपितः अनित्यक्तं भवता अत्र आत्यन्तिके दुःखाभावे च सुखशब्दवचनात् आगमे सत्यपि अविरोधः इति एवं तत्र नित्यं ज्ञानमानन्दं ब्रह्म इति नित्यत्वमस्ति नित्यम् आनन्दमिति श्रूयते तस्य का गतिः इति चेत् दुःखाभावे उपचर्यते इत्युक्तं यदा ज्वरितः यः ज्वरापगमे यथा सुखी संवृत्तः इति वार्तिकीयकारेण उदाहृतं तद्वदेव अत्र इदानीं तादृशदुःखाभावे इदानीं लोके औपचारिकः प्रयोगः दृष्टः तथैव अत्र श्रुतौ अपि इदानीं नित्यत्वं यत् सुखस्य तत् दुःखाभावपरतया वर्णनीयम् इति किञ्चित् एकदेशी मतं मया इदम् एवं श्रुतं युज्यते वा इति न ज्ञायते दुःखध्वंसः मोक्षः इति स्थाने दुःखप्रागभावः इति पक्षः इति यतः दुःखप्रागभावः इत्युक्ते वस्तुगत्या सोऽपि अप्रसिद्धो भविष्यति इतः परं दुःखं नोत्पद्यते इत्यस्याम् अवस्थायां दुःखप्रागभावोऽपि अप्रसिद्धः एव इति कृत्वा तत् खण्ड्यते इति भाति परन्तु तत्र प्रश्नः कीदृशः अस्ति दुःखस्य तु क्षणिकत्वादेव द्वितीयक्षणवृत्तिध्वंसप्रतियोगित्वादेव तस्य नाशाय तत्त्वज्ञानस्य अपेक्षा नास्ति दुःखप्रागभावः इति पक्षः कथञ्चित् युक्तः कुतः अयुक्तः इति वदामि आत्यन्तिकदुःखप्रागभावः इत्युक्तौ यदा दुःखम् अस्ति
इतः परं दुःखं न भविष्यति। इतः परं यदि नैव भविष्यति नैव भविष्यति तर्हि प्रागभावः अप्रसिद्धः। प्रागभावः अप्रसिद्धः सत्यम्। इदानीं दुःखं तद्व्यक्तिप्रतियोगः वदामि, तदानीं प्रागभावः अप्रसिद्धः, तत्र समन्वयः भवति। यदा दुःखं जायते आत्यन्तिकं दुःखं, ततः प्राक् तस्य दुःखस्य प्रागभावः चरमदुःखं जायते। चरमदुःखं जायते, आत्यन्तिकदुःखप्रागभावः तत् प्राक्षणे वर्तते। तदानीं मुक्त इति व्यवहारः नास्ति किल। ततः परं तु अयम् अस्य प्रागभावः, अस्य आत्यन्तिकं यद् दुःखं तस्य यः प्रागभावः अप्राक्षणे अस्ति, स्वयं तु आत्यन्तिकदुःखप्रागभावः सः, तदानीं मुक्त इति व्यवहारः नास्ति। परन्तु अयं प्रश्नः अस्ति खलु, दुःखध्वंसस्य तु द्वितीयक्षणे स्वयमेव जायमानत्वात् तदर्थं तत्त्वज्ञानस्य अपेक्षा नास्ति। अतएव आत्यन्तिकत्वम् इति उच्यते किल। अतएव आत्यन्तिकत्वांशे तत्त्वज्ञानस्य प्रयोजकत्वं भवद्भिः यत् स्थलमुक्तं तत्र दुःख अत्यन्ताभावः इति व्यवहारः स्यात् खलु। अत्र वयमपि तत्र वेदान्तिभिरपि उच्यते किल, नायं सर्पः रज्जुरेषा इत्युक्तौ स्वतः एव भयं निवर्तते, किञ्चित् क्षणानन्तरं तस्य आप्तोपदेशः किं करिष्यति? आप्तोपदेशः पुनः भयोत्पादनं वारयति, एवं किल वक्तव्यं। नायं सर्पः रज्जुरेषा सर्वत्रापि दुःख जन्म प्रवृत्तिदोषमिथ्याज्ञानानाम् अपायशब्देन अनुत्पत्तिरेव उच्यते वा इति। अपायध्वंसे उच्यते, ध्वंसे मुख्यशब्दः। परन्तु प्रश्नः क्रियते सर्वैरपि, दुःख जन्म प्रवृत्ति दोषमिथ्याज्ञानानाम् उत्तरोत्तरा विवरणं दृश्यते तदा इतः परं शरीरान्तरं न आरभ्यते। उत्तरोत्तरापाये तदनन्तरापायात् अपवर्गः इति किल। तत्र एवम् उच्यते, किं भवति, मिथ्याज्ञानापाये दोषाः अपयन्ति, दोषापाये प्रवृत्तिरपयति, प्रवृत्त्यपाये जन्म अपयति, जन्मापाये दुःखापायः इत्यस्ति। उत्तरोत्तर अपाये इत्यस्ति, उत्तरोत्तरापाये तदनन्तरापायात् अपवर्गः। तत्र दुःखे कथम् अन्वयः? दुःखे अन्वयः कथम् इत्युक्ते दुःख जन्म प्रवृत्ति दोष मिथ्याज्ञानानाम् उत्तरोत्तरापाये उत्तरोत्तरम् अपैति चेत् तद् अनन्तरस्य पूर्वस्य अपायात् अपवर्गः किल। अपायात् अपवर्गः इति दुःखापायात् अपवर्गः, दुःखापाये किल अपवर्गः, दुःखापायात् अपवर्गः इति कथं वक्तुं शक्यते इति कश्चन प्रश्नः क्रियते। वृत्तौ विश्वनाथैः दुःखहेतुः इति व्याख्यानं कृतमिति भाति। दुःखहेतुः इति वा दुःखप्रागभावः इति वा कश्चन अर्थः वर्णितः। केचन तावत् तत्र तु अस्य अन्वयः नास्ति इति वदन्ति। दुःखे अन्वयः नास्ति, अन्यत्रैव अन्वयः। औपचारिकव्यवहारः इति न दुःखापायः, तत्र इदमपि वदन्ति दुःखापायात् इत्यस्ति किल। यद्यपि अपवर्गत्वं तत्र तु अयं दुःख अपायात् इत्यस्ति किल, पञ्चमी विभक्तिः, पञ्चम्याः प्रयोज्यत्वम् अर्थः। आवृत्तः अयम् अपायशब्दः एकत्र अभेदार्थकः भवति इत्यपि केचन वदन्ति, परन्तु क्लिष्टा गतिरित्येव। अपवर्गः इत्यस्य अपवर्गव्यवहारः इति कर्तुं शक्यते वा? किमर्थं तावत्पर्यन्तं गन्तव्यं? दुःखापायात् दुःखापाये एव अपवर्गव्यवहारः। दुःखापाय एव ध्वंसः यदा भाष्ये अपयन्ति अपयन्ति इति पुनः पुनः प्रयुक्तमस्ति। यदि तत्र अपायशब्दोऽपि ध्वंसे अनुत्पत्तिर्नाम प्रागभावः, प्रागभावे इति विवक्षितं स्यात्। ते अवक्ष्यन् किल, तदेव प्रागभावत्वेन घटयितुं न शक्यते। प्रागभावः ध्वंसस्य तु अन्यथा सिद्धत्वम्। एकं विषयः, प्राचीनग्रन्थे प्रागभावे एव नास्ति वस्तुतः। उदयनाचार्यस्तु प्राग्ध्वंसादिविकल्पेन च अनन्त्यप्रसङ्गः शक्तिनिरूपणे उक्तमस्ति, परन्तु प्राक् इत्येव प्रयोगः कृतः। ध्वंसं प्रति इदानीम् अनुत्पत्तिशब्दः प्राचीनकाले प्राचीनग्रन्थेषु अनुत्पत्तिः प्रागभावः इत्येव उच्यते। प्रत्ययरत्यन्ताभावस्तु प्राचीनग्रन्थेषु उत्पत्तेः अत्यन्ताभावः इति तु नोच्यते। ते तावत्
अत्यन्ताभावस्य तृतीयप्रतियोगिकत्वं स्वीकुर्वन्ति किल, अतः ते स्पष्टतया एव ध्वंसः प्रागभावः इत्येव लिखन्ति। परन्तु प्रागभावविषये तथा विवेचनं तु प्राचीनग्रन्थे तु न दृश्यते, दीशितिकारैः न स्वीकृतम् इति लिखन्ति अत्र दिनकरीये। मध्यकाले तु वस्तु सर्वैरपि स्वीकृतमस्ति। इदं युज्यते वा दुःखध्वंसः इत्यस्य दुःखत्वावच्छिन्नप्रतियोगितागध्वंसः इति वक्तुं न शक्यते। ध्वंसस्य सामान्यधर्मावच्छिन्नप्रतियोगितागत्वान् अङ्गीकारात् अतः एकविंशतिः इति परिगणनं कृत्वा नवीनैः उच्यते दुःखत्वावच्छिन्नध्वंसः इत्युक्ते को दोषः? दुःखध्वंसस्य एवं श्रुतं ध्वंसस्य सामान्यधर्मावच्छिन्नप्रतियोगितागत्वं न ध्वंसप्रागभावयोः सामान्यधर्मावच्छिन्नत्वे मानाभावादि दिनकरी लिखितं सामान्यधर्मावच्छिन्नत्वे सामान्यधर्मावच्छिन्नप्रतियोगितागत्वं नास्ति इति उच्यते, परन्तु प्राचीनमते तु स्वीक्रियते। अयं यः दुःखध्वंसः इतः परं दुःखस्यैव अनागमित्वात् अभावित्वात् अयं दुःखत्वावच्छिन्नध्वंसः एव। तर्हि विशिष्य एकविंशतिः इति परिगणनस्य का आवश्यकता? दुःखत्वावच्छिन्नप्रतियोगितागध्वंसः इत्येव सौलभ्येन व्यवहर्तुं शक्यते किल प्राचीनरीत्या। परन्तु कानि तानि दुःखानि इति ज्ञातव्यं किल। परन्तु दुःखत्वावच्छिन्नप्रतियोगिताभावः इत्युक्ते ध्वंसः इत्युक्ते तत्र शरीरादीनां ग्रहणं कृतम् इति तु न ज्ञायते, तदर्थं परिगणना कर्तव्यम्। तत्र मया उक्तं किल भाष्ये उक्तं चेत् तस्य ध्वंसाय यस्य ध्वंसः अपेक्षते स सर्वोऽपि अर्थसिद्धः न भवति वा? अन्यदीयदुःखध्वंसः अस्य कथं भवितुमर्हति? एवम् अन्यदीयदुःखध्वंसः अत एव मुक्तः तस्मिन् कथम् अन्यदीयदुःखध्वंसः सः इत्युक्ते दुःखत्वावच्छिन्नध्वंसः दुःखत्वावच्छिन्न उच्यते वा? तत्र तु स्वसमानाधिकरण इति उच्यते, तथा परिष्कारं कृत्वा दुःखत्वावच्छिन्नः तथा वक्तुं शक्यते। तत्र तु दुःखशब्दः पारिभाषिकः, एवं पारिभाषिकः स्वकीयान्येव सर्वाणि अत्र स्वीकुर्मः। इदानीं पारिभाषिकत्वं मास्तु इति अहं तथा पृच्छामि। पारिभाषिकत्वं मास्तु, दुःखत्वावच्छिन्नप्रतियोगितागध्वंसः सामानाधिकरणे निवेशयामः। दुःखत्वं पारिभाषिकमेव स्वीकर्तव्यं। स्वीकर्तव्यम् इति कुतः इति पृच्छन्ति। किमर्थमिति? अन्यथा तु शरीरादीनां ध्वंसः न भवतु। तत्र किं भवतु तेषां प्रश्नः, शरीरादीनां गणना मास्तु, भवतु। तस्य कृते यद्यत् यस्य ध्वंसः अपेक्षते सः आर्थिकः लब्धः सुखध्वंसोऽपि। यतः सुखं तु लौकिकविषयसुखं दुःखसमानाधिकरणमेव। तत्तु द्रष्टव्यं, व्याख्यातुं यथा कृतमस्ति। इदानीं स्वापकालादिषु दुःखध्वंसः दुःखत्वावच्छिन्नप्रतियोगितागध्वंसः आत्यन्तिकत्वनिवेशः आवश्यकः। स्वापकाले नास्ति। मया आत्यन्तिकत्वनिवेशो न न स्वापकाले पुनः दुःखं भविष्यति किल, अतः आत्यन्तिकत्वं निवेश्यते। आत्यन्तिको दुःखध्वंसः एवम्, अतः तद्घटितं। शरीरादिकं कुतः इति पृच्छन्ति। जन्यः कश्चन सुखसामान्यभावः एवं स्वीकृतः इति भाति। एवं जन्यः सुखसामान्यभावः तत्र अत्यन्ताभावविषये टीकायां पृष्टमिति भाति। दुःख अत्यन्ताभावः मोक्षः भवतु। किमर्थं दुःखध्वंसः इति उच्यते इति चेत् दुःख अत्यन्ताभावस्तु अस्य न भवत्येव। इदानीं तु सः दुःखी अस्ति, दुःख अत्यन्ताभावः तस्य कथं भवितुमर्हति? सः दुःखी पुरुषः मम दुःख प्राचीनरीत्या मम दुःख अत्यन्ताभावः भवतु इति सः कथं वाञ्छितुं शक्नोति? अतः विद्यमानं दुःखं नाशयितुमेव सः इच्छति इति तैः लिखितमस्ति, टीकायां लिखितम्। यद्यपि लक्षणानि अन्यान्यपि कर्तुं शक्यन्ते इति भाति खलु। शरीराभावः बहूनि लक्षणानि कर्तुं शक्यन्ते। पश्यन्तु, वेदान्ते तु भवतां मते अस्माकं मते अविद्यानिवृत्तिर्मोक्षः इति उच्यते। अपरोक्षज्ञानं। परन्तु किं भवति तत्र किं भवति? स्वरूप आविर्भावः मोक्षः, स्वस्वरूप आविर्भावः मोक्षः इति
उच्यते। परन्तु मुमुक्षोः इच्छा विषयतावच्छेदकधर्मपुरस्कारेण तस्य मुमुक्षोः इच्छा विषयतावच्छेदकधर्मः कः? दुःखाभावत्वं तावदेव। दुःखाभावत्वं सुखत्वं वा किं तर्हि स्वस्वरूपाविर्भावः मोक्ष इति वेदान्तेपि कथम् उच्यते? अस्माकं मतेपि उच्यते, भवतां मते कुतः उच्यते? सा तद् इष्टवान् वा? किम् इष्टवान्? मम दुःखं गच्छतु इति किल इष्टवान्? आनन्दरूपत्वेन सुखस्य दुःखाभावस्य च पुरुषार्थत्वात् तत्र पर्यवस्यति। अत्यन्तदुःखनाशे सति श्रुत्युक्तत्वात् सः निरतिशय आनन्दे पर्यवस्यति। एवं किल? चरमदुःखध्वंसः एव मोक्षः इति चरमदुःखध्वंसो नाम कः? दुःखप्रागभाव असमानकालीनः असमानकालीनः दुःखध्वंसः चरमदुःखध्वंसः। कस्य दुःखस्य प्रागभावः इति कस्य तत्र तु एवं कर्तव्यं तत्र नास्ति श्रूयतां स्वसमानाधिकरण दुःखप्रागभाव समानकालीनः यः दुःखध्वंसः तद्भिन्नत्वेन निवेशनं स्वपदार्थः प्रतियोगितया प्रागभावपदं नापेक्षते दुःखपदमेव तदपि अस्ति। प्रसिद्धमेव अस्ति दुःखमपि प्रसिद्धं दुःखप्रागभावे प्रसिद्धः परन्तु तद् समीचीनं मया दुःखप्रागभावे इति सूत्रे विद्यमानं दुःखपदं तु न युज्यते अपायशब्दान्वयः न भवति वृत्तिकारैः दुःखपदं शरीरात् तत्र कथमिति चेत् कदाचित् स्वसमानकालीन दुःखम् अप्रसिद्धं भवति तदानीं मम सुखं भवति तदानीं दुःखं कदाचित् न भवति चेदपि दुःखप्रागभावस्तु भवति। दुःखाभावात् दुःखापायाद् अपवर्गः इति कथम् इति प्रश्नः आसीत्। आचार्यरुक्तं तस्य उत्तरं दत्तं तस्मात् वृत्तिकारैः दुःखशब्दस्य शरीरादिपरत्वं नास्ति शरीरापायोपि मोक्षः शरीरापायात् दुःखापायात् तत्र तदा दुःखापायः अन्ते भविष्यति स एव अपवर्गः इति अबोधितं स्यात्। सूत्रे तद्बोधनार्थं दुःखापायोपि तत्र निवेशनीयं परन्तु अपायादित्युक्तत्वात् पुनः तथैव मम तु एवं भाति सूत्रे दुःखशब्दः वर्तते किल दुःखजन्म प्रवृत्ति तत्र बाधना लक्षणं दुःखम् इत्यत्र एतत् तदत्यन्ते इत्यत्र तच्छब्दार्थः एतत् सर्वमपि केवलं दुःखमेव वदति इति मम भाति। तत्र तु 21 दुःखानां स्वीकरणे तथा औचित्यं न दृश्यते इति मम अपवर्गस्वरूपं दुःखध्वंसः दुःखापायाद् अपवर्गः इत्यत्र दुःखपदं शरीरादिपरं स्वीक्रियते इति आशयः वक्तुं शक्यते। एकः ध्वंसस्तु नास्ति समुदायः स च समुदायः एकः घटकः यदा यदा भवति तदा सः सम्पन्नः भवति अन्तिमः घटकः तत्र भवति दुःखध्वंसः। इदमपि अतः दुःखध्वंसः यदा भवति तदा अयं समुदायः निष्पन्नः भवति। टेङ्से भवता सम्यक् उक्तं तत्र किम् उक्तमस्ति मया तु दुःखत्वावच्छिन्न इत्युक्तं किल तत्र कश्चन परिष्कारः कृतः वर्तते। दुःखशब्देन 21 स्वीक्रियन्ते चेत् तेषां सर्वेषामपि ध्वंसप्रतियोगितावच्छेदकम् एकं न भवितुमर्हति तस्य अभिप्रायः। पारिभाषिकम् एकं दुःखत्वं स्वीक्रियते चेत् भवितुमर्हति। पारिभाषिकं दुःखत्वं प्रतियोगितावच्छेदकम् आत्यन्तिकदुःखत्वं तदपि आत्यन्तिकदुःखत्वं क्रमेण इति कुतः युगपद् भवतु युगपद् न भवति वा? युगपद् भवितुमर्हति अस्ति न जनकनाशेन जन्यनाशः अस्ति अस्मात् क्रमिकत्वम् अङ्गीकर्तव्यमेव। केषाञ्चित् विशिष्टवेषेण ध्वंसः वक्तव्यः।